देव्यो नमः आह्वयामि स्थापयामि। ॐ गायत्र्यै नमः आह्वयामि स्थापयामि। ॐ ऋग्वेदाय नमः आह्वयामि स्थापयामि। ॐ यजुर्वेदाय नमः आह्वयामि स्थापयामि। ॐ सामवेदाय नमः आह्वयामि स्थापयामि। ॐ अथर्ववेदाय नमः आह्वयामि स्थापयामि। ॐ अग्नये नमः आह्वयामि स्थापयामि। ॐ आदित्येभ्यो नमः आह्वयामि स्थापयामि। ॐ एकादश रुद्रेभ्यो नमः आह्वयामि स्थापयामि। ॐ वरुणभ्यो नमः आह्वयामि स्थापयामि। ॐ गन्धर्वाय नमः आह्वयामि स्थापयामि। ॐ ऋषयो नमः आह्वयामि स्थापयामि। ॐ वरुणाय नमः आह्वयामि स्थापयामि। ॐ वायवे नमः आह्वयामि स्थापयामि। ॐ नवननाय नमः आह्वयामि स्थापयामि। ॐ यमाय नमः आह्वयामि स्थापयामि।